गुरवे सर्वलोकानां विषये भवरोगिणां भवये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। अनुग्रहाय लोकानाम् अवतीर्णाय विष्णवे क्लेशापहाय कृष्णाय पार्थसारथये नमः। ॐ श्रीकृष्णाय परस्मै ब्रह्मणे नमः। ॐ नमो भगवते वासुदेवाय। श्री अभेदानन्दभारती प्रसीद प्रसीद। अथ पञ्चदशोऽध्यायः पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलमदशाहम् अश्वत्थं प्रागुरव्ययं छन्दांसि यस्य पर्णानि यस्सं वेद स वेदविद्। अदच्चोत्तं प्रसदा सत्यशाः गुणप्रवर्ता विषयप्रवाला। अदच्च मूलानुसन्ददानि कर्मानुबन्धीनि मनुष्यलोहे। न रूपमस्येक ततोपलभ्यते नान्दो न जातिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गदानानि वर्धन्ति भूया। तमेव चाद्यं पुरुषप्रपद्ये यतः प्रवृत्तिप्रसृता पुराणी। निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा। द्वन्द्वैव मुक्ता सुखदुःखसज्ञैर्गच्छन्त्यमूढा पदमव्ययं तत्। न तद्भासयते सूर्यो न शशाङ्को न पावकाः यद्गद्धा न निवर्धन्ते तद्धाम परमं मम। ममेवांशो जीवलोके जीवभूतः सनातना। मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यदवाप्नोति यच्चाप्यक्रमतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्। श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते। उत्क्रामन्तं सिदं वावि उज्ञानं वा गुणानिदं विमूढानानि पश्यन्ति ज्ञानचक्षुषा। यदन्तो योगिनः शैनं पश्यन्त्यात्मन्यवस्थितं यदन्तोऽपि कृतात्मानो नैनं पश्यन्त्यचेतसा। यदादित्यगतं तेजो जगद्भासयते अखिलं यच्छान्द्रमधियज्ञागं तत्तेजो विद्धि मामहम्। गामावश्य च भूतानि धारयामि हमोजसा पुष्णामि चौदशी सर्वा सोमो भुक्त्वा रसात्मका। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रिता प्राणापानसमायुक्तः पचामन्यं चतुर्विधम्। सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मिदज्ञानमपोहनं च। वेदे च सर्वैरहमेकवेद्यो वेदान्तकृद्वेदविदेक चाहं। दाव्यमौ पुरुषल्लोके क्षरः चाक्षर एव च। क्षरः सर्वाणि भूतानि कूटस्थो अक्षरमुच्यते। उत्तमः पुरुषस्तन्य परमात्मेदिता यो लोकत्रयमापश्य विवर्तव्ययमीश्वरा। यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमा। अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमा। यो मामेव सम्मूढो ज्ञानादिपुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत। इति गुह्यतमं शास्त्रं विदमुक्तं मया नः। एतद्बुद्ध्वा बुद्धिमान् च कृतकृत्यश्च भारत। हरिः ओम्। इति श्रीमद्भगवद्गीतासु उपनिषत्सु